व्याकरण शास्त्र तृतीय खंडम। इति हल संज्ञायां हलन्त्यमिति सूत्रस्याष्टाध्याय्यां सकृत् पठितस्याप्यावृत्त्या प्रथमेन हल अन्त्यमित्यनेन हलित सूत्रान्त्यमित संज्ञकमित्यर्थकेन इत पदार्थ ज्ञाने जाते। न हल पदार्थ जाते, हल पदार्थ ज्ञाने जाते। आदिरन्तेन सहिते सूत्रस्य वाक्यार्थ बोधात् हल संज्ञायां सिद्धायां द्वितीयस्य हलन्त्य इत्यस्य उपदेशोन्त्यं हलित संज्ञा स्यात् इति वाक्यार्थ बोधा। संपद यद इत्यर्थः। यदि तु हलन्त्यमिति सूत्रं न वर्तेत तदा इत पदार्थ ज्ञानम हल पदार्थ ज्ञानाधीनम, हल पदार्थ ज्ञानम च इत पदार्थ ज्ञानाधीनम इति हल पदार्थ ज्ञाने इत पदार्थ ज्ञानयोरन्योन्याश्रयात् हलन्त्यम आदिरन्तेन इत्यनेन उभयोरपि वाक्यार्थ बोधो न स्यात्। तदुक्तं भाष्यकारे अन्योन्याश्रय कार्याणि न प्रकल्पन्ते तथा नौर्नाविव बद्धा नेतरत्राणाय भवति। अस्यार्थः तथा अन्योन्यापेक्षानि कार्याणि न सिद्ध्यन्ति तथा प्रवाहे नौकायां बद्धा नौ इतरस्या अन्यस्यानावः परित्राणाय स्थिरजाय न भवति। स्थिरताजनका न भवति। उभयोरपि नौकयोः स्थिरजाय परस्परावलम्बापेक्षत्वात् इति। तथा च अन्योन्याश्रयमपि कार्यं दृश्यते तथा शकटं नावं वहति नौश्च शकटं तत्र नौ शकटयोः परस्परापेक्षत्वेपि कार्यनिर्वाहः न चात्र कस्मिन् कार्ये अन्योन्याश्रयत्वं नौ कर्तृक शकट वहने वा शकट कर्तृक नौ वहने वा नाद्यः न शकटं वहन्ति नौ वहने सहकारितया शकटमपेक्षते नो द्वितीयः स्थले नावं वहतः शकटस्य वहन सहकारितया नौकानपेक्षत्वात् इति वाच्यम्। धान्यादिरूप वस्त्वन्तरस्य दूरदेशान्तरप्रापणरूपे कार्ये नौ शकटयोः परस्पराश्रयत्वात् एवं च प्रकृतेऽपि नान्योन्याश्रयत्वं दोषावहमिति चेत् भ्रान्तोऽसि। अन्यदपि हि तत्र किञ्चित् भवति जलस्थलं वा तत्र जले नौ शकट वहति अस्थिरे तु शकटमेव नावमिति नान्योन्याश्रयो दोषः। तथा हि एकदा परस्परापेक्षायाम् अन्योन्याश्रयत्वं नाम दोषः कार्यं विघटयति। नो चास्य नौ शकटयोः धान्यादेशान्तरप्रापणे जुगपद परस्परापेक्षा नहि जले नौ शकटं धान्यादिकं च वहन्ति तदानीं वहन सहकारितया शकलमपेक्षते नो वा स्थले शकलमपि धान्यादिकं नावं च वहत् तदानीं नौ सहकारमपेक्षत इति नास्ति योगपद्येन परस्परापेक्षणम् इति। ननु
जुगदपि परस्परापेक्षणे कार्यं दृश्यते यथा त्रिविष्टब्धकेन दीपादिधारणम् इति चेन्न तत्र बन्धुकसूत्रसहकारेण कार्यसम्पत्तेः नहि तिस्रो दष्टयः परस्परमात्रमपेक्ष्य दीपादिधारणं निर्वाहयन्ति किन्तु बन्धुकसूत्रबलात् यत्र यन्यसहकारेण कार्यं सम्पद्यते तत्र नान्योन्याश्रयत्वस्य दोषत्वम् तथा चैत्रेण घटयोः परस्पराघातात् भङ्गेः अथ बन्धुकसूत्रमन्त्रेणापि तिस्रो दष्टयः परस्परमाश्रितास्तिष्ठन्ति धारयन्ति च दीपम् तत्र कथमन्योन्याश्रयत्वं दोषायनो कल्पते इति चेत् हन्तभोश्चले आधारे कथं न तथा तिष्ठन्ति तत्र अस्थिर आधारोपेक्षित इति चेत् तर्हि कथं परस्पर मात्राश्रिता इति ब्रूषे। वस्तुतस्तु अन्योन्याश्रयतायाः कार्यविरोधित्वे कारणासंबलनमेव हेतु एवं च यत्रान्योन्याश्रयवशात् कारणं न संबलति न भवति तत्र कार्यं यत्र तु न तथा तत्र भवत्येव कार्यम् प्रकृति च वाक्यार्थबोधे पदार्थज्ञानस्य कारणत्वेन आदिरन्त्यनेति सूत्रद्बोधे यत्पदार्थज्ञानस्य कारणत्वात् पूर्वं तद्भावे तद्वाक्यार्थबोध सामग्र्याविरहेण तद्वाक्यार्थबोधो न स्यात् च हरपदार्थज्ञानाभावात् ढलन्तमित्यस्यापि वाक्यार्थबोध इति हान्योन्याश्रयत्वं दोषः। दृष्टान्तेऽपि प्रवाह पतितनावोः परस्परबन्धनेऽपि तदस्थिर्जं तथा तत्रापि कारणासंबलनमेव युक्तिः चलवस्तुनः स्थिर्जैः प्रबलस्थिरवस्तुना सह बन्धनं हेतुः न च द्वयोरध्रुवत्वे तत्सम्भवति। अथात्रावृत्तो किं प्रमाणमिति चेत् उच्यते अनेन हलिसूत्रान्त्यमात्रस्येत्वविधाने युगाय प्रत्याहारा सिद्ध्या ईको जनचित्यादीनां साधबोधाजनकत्वेन वैजर्थ्यापत्तिः एवं न विभक्तो तुष्मा इति सूत्रस्य वैजर्थ्यापत्तिश्च तुष्मानामित्वा प्राप्तेः तस्मादुपदेशे अन्त्यो हल इत्संज्ञा इत्यर्थ परत्वम् आवश्यकम् अन्योन्याश्रय परिहाराय हलित सूत्रान्त्यमिति इत्यर्थ परत्वम् अपि न चैकेन सूत्रे नोभय विधार्थबोधः संभवति सकृदुच्चरितन्याय विरोधात् अतः आवृत्ति इति आस्थीयते। ननु निषेधशास्त्रस्य वाक्यार्थबोधे जाते तद्विषयं परित्यज्य शास्त्रं प्रवर्तते अन्यथा भुक्तवन्तं प्रति ब्रूयान्मा भुङ्क्था इति किं तेन कृतं स्यादि इति न्यायेन निषेधस्य वैयर्थ्यं स्यात्। एवं च प्रकृते न विभक्ता वित्तस्य हलन्त्यमिति संज्ञा हलन्त्यमिति संज्ञा विधेयः प्रागेव वाक्यार्थबोधः कर्तव्यः। शौचो न संभवति विभक्ति पदार्थ ज्ञानाभावात् हलन्त्यमिति सूत्र प्रवृत्त्युत्तरमेव सुपतिं पदार्थ ज्ञान द्वारा विभक्ति प्रदान ज्ञान संभवात्। एवं च यत् पदार्थ ज्ञानाधीनं सुप्तिं पदार्थ ज्ञानम असुप्तिं पदार्थ ज्ञानाधीनं च विभक्ति पदार्थ ज्ञानम तदधीनं
न विभक्ता वित्तस्य वाक्यार्थ ज्ञानम तद्वाक्यार्थ बोधोत्तरम च तद विषय ज्ञानेन तम परित्यज्य हलंतमिति संज्ञा प्रवृत्ति कर्तव्येति चक्र कापत्तिरिति चेन्न फलाभावेन लोगादि विधि सामर्थ्येन न विभक्ता विश्वत सामर्थ्येन च लोक सिद्धस्यापि भुक्तबन्तमिति न्यायस्य हानाश्रयणात्। अग्रे